अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। बिहार पश्चिम बंगाल राज्याभ्यां विशिष्टं दिनम् अद्य। प्रधानमंत्री नरेंद्र मोदी एतयोः राज्ययोः 12,000,000,000 विकासपरियोजनाः समारभेत। प्रविधि संपर्क विद्युतादि क्षेत्रेषु युक्ताः भवेयुः नूतनायामाः। पहलगाम इत्यत्र निर्दोषजनानां हननक्रमे संलिप्तं द रेजिडेंट्स फ्रंट इत्येतत् संघटनं संयुक्तराज्यामेरिकया आतङ्किसंघटनत्वेन घोषितम्। अधिगृहीता भवेत् तत्सम्बद्धा सम्पत्तिः, अनुदानमपि भवेत् अवरुद्धम्। भारतीय नौसेनायाम् अद्य सम्मिलितः भवेत् निस्तार इत्याख्यः जलपोतः। जलान्तरवर्ति नौकानां साहाय्याभियानक्रमे भविष्यति अनेन सहायता। प्रथमः स्वदेशनिर्मितः डाइविंग सपोर्ट वेसल सुविधान् समन्वितः एषः जलपोतः विशाखापत्तनम् इत्यत्र नौसेनायां भवेत् सम्मिलितः। आगामिषु 3-4 वा दिनेषु मध्यप्रदेशोत्तरप्रदेशयोः अतिवृष्टिपरा रक्तवर्णीया सञ्चेतना। पंजाबं हरियाणाम् अथ च राजस्थानं समेत्य पर्वतक्षेत्रेषु अपि अत्यधिकवृष्टेः अस्ति संभावना। एशिया महाद्वीपस्य सर्वतः प्राचीनायाः फुट्बॉल प्रतियोगितायाः डूरण्ट् कप इत्येतस्याः पुरस्कारराशिः अभिवृद्धा भवेत्। त्रिगुणितः जातः पुरस्कारराशिः 23 जुलाई मासस्य 23 दिनाङ्कतः समारभेत एषा प्रतियोगिता। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य बिहार पश्चिम बंगाल राज्ययोः यात्राम् उद्दिश्य प्रस्थितः स्यात्। राज्यद्वयस्य प्रस्थानक्रमे प्रथमं तावत् प्रधानमंत्री बिहार राज्यस्य मोतिहारी जनपदे भूयोपि 200,700 कोटिरूप्यकाणां विभिन्नविकासपरियोजनानां शिलान्यासम् उद्घाटनं च कुर्यात्। एताः विकासपरियोजनाः रेलमार्ग, ग्रामीणविकास, मत्स्यपालन, सूचना प्रविधिक्षेत्रैः सम्बद्धाः सन्ति। प्रधानमंत्री तत्र एकां जनसभाम् अपि सम्बोधयेत्। एतदतिरिच्य प्रधानमंत्री गृहप्रवेशानन्तरं 12,000 लाभार्थिभ्यः आवासानां कुञ्चिकाः अपि प्रदद्यात्। बिहार राज्यस्य अनन्तरं प्रधानमंत्री नरेंद्र मोदी पश्चिम बंगाल राज्यस्य यात्रां कुर्यात्। अत्रान्तरे मध्याह्ने प्रायः 3 दुर्गापुरस्थले 5 कोटितः अपि अधिकमूल्यात्मिकानां विभिन्नानां विकासपरियोजनानां शिलान्यासम् उद्घाटनं च असौ समाचरेत्। अत्रावसरे प्रधानमंत्री पश्चिम बंगाल राज्ये जनसमूहम् अपि सम्बोधयेत्। राष्ट्रपति पदासीना द्रौपदी मुर्मु नवदिल्ली स्थिते विज्ञानभवने गतदिने ऐषमः प्रतिष्ठितान् स्वच्छता सर्वेक्षण पुरस्कारान् प्रदत्तवती। उत्कृष्ट स्वच्छता संवलितानां 10,00,000 जनसंख्यायुतानां नगराणां श्रेणीक्रमे इंदौर नगराय प्रथमः पुरस्कारः, सूरत नगराय द्वितीयः पुरस्कारः, नवी मुंबई इति स्थलाय तृतीयः, अथ विजयवाड़ा इत्येतस्मै नगराय चतुर्थः पुरस्कारः प्रदत्तं गतः। तत्रैव उत्कृष्टनगराणां 3,00,000तः 10,00,000 जनसंख्या संवलिते श्रेणीक्रमे नोएडा स्थलाय प्रथमः, चंडीगढ़ नगराय द्वितीयः, मैसूरू नगराय तृतीयः पुरस्कारः प्रदत्तं गतः। एतदतिरिच्य श्रेष्ठ स्वच्छ सर्वेक्षणक्रमे अहमदाबाद नगरं शीर्षस्थानं, भोपाल नगरं द्वितीयम्, अथ लखनऊ नगरं तृतीयं स्थानं प्राप्तवत्। अवधेयं यत् ऐषमः विश्वस्य बृहत्तमनगराणां स्वच्छता सर्वेक्षणस्य 9मं संस्करणमासीत्। एतत् स्वच्छता सर्वेक्षणं रिड्यूस्, रीयूस्, रिसाइकल इत्याख्ये विषये केन्द्रितमासीत्। स्वच्छता सर्वेक्षण पुरस्कार प्रदानानन्तरं राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या विजेतृभ्यः शुभकामनाः प्रदत्तवती, अथ स्वच्छतामित्राणां प्रयासं प्रशंसितवती। राजस्थान राज्यस्य जयपुर नगरे वृत्तिसहकारोत्सव सम्मेलनस्य आयोजनम् अभवत्।
कार्यक्रमे केन्द्रीय गृह सहकारिता मंत्री अमित शाह मुख्य अतिथिरूपेण सम्मिलितः अभवत्। असौ तत्र उक्तवान् यत् विगतेषु 11 वर्षेषु मोदी प्रशासनेन देशे 60 कोट्यधिकेभ्यः निर्धनेभ्यः गृहाणि, शौचालयाः, वातेन्दनसुविधा, विद्युत्, निःशुल्कखाद्यान्नादि सुविधाः च प्रदत्ताः इति। नरेंद्र मोदी सरकार ने 11 साल के अंदर 60 करोड़ गरीबों के लिए घर, शौचालय, बिजली, गैस, 5 किलो मुफ्त अनाज और इसके साथ साथ 5 लाख तक की फ्री दवाइयों का और इलाज का व्यवस्था नरेंद्र मोदी जी ने किया है। ये सारी योजनाओं का क्रियान्वयन भजनलाल जी के नेतृत्व में राजस्थान में बहुत अच्छे तरीके से होता है। केंद्रीय मंत्री तत्रैव उक्तवान् यत् देशे सहकारिता माध्यमेन अनेके उत्पादाः समक्षम् उपस्थापिताः। ग्रामीणक्षेत्रेषु सहकारितायाः काचित् प्रमुखा भूमिका भवति, येन गोधूमस्य, सस्यानां, शर्करोत्पादनस्य सर्वस्य क्रयविक्रयस्य च कार्यं भवति। 31 कोट्यधिकाः जनाः सहकारिता क्षेत्रेण सम्बद्धाः सन्ति इत्यपि असौ संसूचितवान्। केन्द्रीय वस्त्रमन्त्रिणः गिरिराजसिंहस्य जापानदेशस्य यात्रा सम्पन्ना जाता। स्वीय यात्राक्रमे गिरिराजसिंहः वस्त्रोद्योगम् इतोपि दृढं कर्तुम् उपवेशनानि कृतवान्। असौ स्वयात्रां महात्मागान्धिवर्यस्य प्रतिमायां पुष्पाञ्जलिं समर्प्य कृतवान् आसीत्। ततः च जुलै मासस्य 15 दिनाङ्के असौ टोक्यो इत्यत्र 16क्रमिकस्य ऐषमः इंडिया ट्रेड फेयर इति मेलनक्रमस्य उद्घाटनमपि कृतवान्। एतद्धि वाणिज्यिकमेलकं भारतीयवस्त्रनिर्यातकेभ्यः जापानदेशीयम् उत्पादं क्रेतुं विशिष्टः मञ्चः अस्ति। गिरिराजसिंहः स्वीयजापानयात्रावधौ समवायानाम् अनेकैः दिग्गजैः अधिकारिभिः सह उपवेशनमपि कृतवान् अथ भारते निवेशं कर्तुं तान् निमन्त्रितवान्। नवदिल्ल्याम् उपराष्ट्रपतिः जगदीप धनखडवर्यः पत्न्याः डॉ सुदेश धनखड इत्यनया समेत्य दिल्ली विकास प्राधिकरणेन विकसितां यमुना वाटिकां निरीक्षितवान्। एतस्मिन् अवसरे दिल्ल्याः उपराज्यपालः वी.के. सक्सेनः उपराष्ट्रपतेः स्वागतं विहितवान्। एतस्मिन् अवसरे उपराष्ट्रपतिः यमुनायाः समीपस्थस्य प्लवक्षेत्रस्य पुनरुद्धारप्रयासान् प्रशस्तवान् अथ उक्तवान् यत् एतेन जनाः नवविकसितेषु सार्वजनिकहरितक्षेत्रेषु व्यायामादिकं कर्तुं प्रोत्साहिताः भवेयुः इति। I am sure the riverfront will match the best in the world, and I have no doubt once it is fully developed, it will be global attraction. This Vatika coupled with this will be the main attraction for Delhi and outside also. The work done by the Lieutenant Governor Vinay Saxena is a game-changing work. दक्षिण कोरिया गणराज्यस्य राष्ट्रपतेः ली जे म्यूंग इत्येतस्य विशेषदूतानां प्रतिनिधिमण्डलं गतदिने नवदिल्ल्यां विदेशमन्त्रिणं डॉ एस जयशंकरं मिलितवत्। एतां सूचनां डॉ एस जयशंकरः एक्स इत्यत्र सामाजिके सञ्जालपटले प्रकाशितवान्। विदेशमन्त्री लिखितवान् यत् उपवेशने आर्थिकप्रविधिरक्षा सामुद्रिकसहयोगादिषु विषयेषु चर्चा समाचरितं गता। भारतेन रक्षाक्षेत्रे इतोपि एकं कीर्तिमानं स्थापितमस्ति। भारतेन स्वीयाः सामरिकक्षमताः इतोपि दृढाः कर्तुं पृथ्वी द्वितीयस्य अथ अग्नि प्रथमस्य प्रक्षेपास्त्रयोः सफलं परीक्षणं कृतम्। वस्तुतः गुरुवासरे ओडिशाराज्यस्य चान्दीपुरस्थिते एकीकृतपरीक्षणकेन्द्रे अनयोः प्रक्षेपास्त्रयोः परीक्षणं कृतं गतम्। विशाखापत्तनम इत्यत्र नौसैन्यजलपोतकेन्द्रे निस्तार इत्याख्यः प्रथमः स्वदेशनिर्मितः
डाइविंग सपोर्ट वेसल इति सुविधा समन्वितः जलपोतः भारतीय नौसेनायां सम्मिलितः भवेत्। समारोहस्य एतस्य अध्यक्षतां रक्षाराज्यमन्त्री संजय सेठः कुर्यात्। एतेन सह नौसेना प्रमुखः एडमिरल दिनेश के त्रिपाठी अथ अन्ये वरिष्ठाः गणमान्याः तत्र उपस्थिताः भवेयुः। एषः जलपोतः गह्वरे समुद्रे अवगाहने सक्षमः अस्ति। जलान्तरवर्ती नौकासम्बद्धेषु साहाय्याभियानेषु एतस्य महत् योगदानं स्यात्। ऋतुविज्ञान विभागस्य पूर्वानुमानानुगुणम् आगामिने दिनत्रये मध्योत्तरप्रदेशस्य अनेकेषु जनपदेषु अत्यधिकवृष्टिः भवितुं शक्नोति। तावत् प्रदेशस्य 20 जनपदेषु तीव्रवायोः प्रवाहपुरस्सरं वृष्टेः सम्भावना अस्ति, येन राज्यस्य कतिपयस्थलेषु जलौघस्थितिः अपि भवेत्। अपरत्र ऋतुविभागेन पञ्जाब हरियाणा राजस्थान राज्यानि समेत्य पर्वतीयस्थलेषु अपि प्रचण्डवृष्टेः सञ्चेतना प्रकटिता अस्ति। पहलगाम आतङ्क्याक्रमणे संलिप्तताम् आलक्ष्य संयुक्तराज्यामेरिकादेशस्य विदेशमन्त्रालयेन TRF इत्येषः आतङ्किसमूहः वैदेशिकातङ्किसङ्घटनत्वेन घोषितः। संयुक्तराज्यामेरिकादेशस्य विदेशमन्त्रालयः TRF इत्याख्यम् आतङ्किसमूहं पाकिस्तानस्थितस्य लश्कर ए तैयबा इत्येतस्य आतङ्किसङ्घटनस्य सहयोगित्वेन प्रतिपादितवान्। अत्र विषये संयुक्तराज्यामेरिकादेशस्य विदेशमन्त्रालयेन प्रकाशिते वक्तव्ये लिखितं यत् TRF इति गुल्मेन जम्मूकश्मीरस्य पहलगामस्थले दुरापादितस्य आक्रमणस्य उत्तरदायित्वं स्वीकृतमासीत्। एशिया महाद्वीपस्य सर्वतः प्राचीनायाः फुट्बॉल प्रतियोगितायाः डूरण्ट् कप इत्येतस्याः पुरस्कारराशिः अभिवृद्धा जाता। एतदनुसारम् अधुना पुरस्कारराशिः त्रिगुणितः जातः। जुलै मासस्य 23 दिनाङ्कतः एषा प्रतियोगिता समारभेत इति अस्ति अवधानयोग्यम्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।